सिर्फ डीडी न्यूज पर। प्रधानमंत्री नरेंद्र मोदी अद्य राजस्थानस्य अजमेर जनपदस्य करिष्यति यात्रां। प्रशासनस्य नववर्षपूर्त्यवसरे तत्र एकां जनयात्रां सम्बोधयिष्यति। पुष्करक्षेत्रे ब्रह्ममन्दिरे च अर्चनां करिष्यति। गृहमन्त्री अमित शाह एतेषु दिनेषु मणिपुरस्य यात्रायामस्ति। अद्य मणिपुरस्य मोरेह अथ कांगपोकपी इत्यनयोः क्षेत्रयोः निरीक्षणं करिष्यति। इम्फाले अद्य सुरक्षा समीक्षोपवेशनमपि करिष्यति गृहमन्त्री। नेपालस्य प्रधानमंत्री पुष्पकमल दहल प्रचंड चतुर्दिवसीयायाम् आधिकारिक यात्रायाम् अद्य नवदिल्लीं प्राप्स्यति। उपराष्ट्रपतिं च मेलिष्यति। उत्तर कोरिया देशेन दक्षिणस्थितस्य समुद्रस्य समीपे अन्तरिक्षोपग्रहस्य प्रक्षेपणस्य कृतः प्रयासः विना संकटं क्षतिसूचनां विना च प्रत्यावर्तितः। जापान दक्षिण कोरिया देशयोः आपात संकट संसूचनं प्रति स्वीकृतम्। खेलो इंडिया यूनिवर्सिटी गेम्स इत्येतासु क्रीडासु अद्य लक्षवेध क्रीडानाम् अन्तिमं दिनं। नैकेभ्यः पदकेभ्यः भवेत् स्पर्धा। तत्रैव बैडमिंटन, वेटलिफ्टिंग, मुष्टि स्पर्धाः अपि आयोक्ष्यन्ते। फ्रेंच ओपन टेनिस प्रतियोगितायाः पुरुषैकल वर्गे महापरिवर्तनम्। द्वितीय वरीयता प्राप्तः डेनिल मेदवेदेवः परास्तः सन् अभवत् क्रीडा बाह्यः। चतुर्थ वरीयता प्राप्तः कैस्पर रूडः प्राप्तवान् द्वितीये चक्रे। महिला एकल वर्गे शीर्षस्थितया इगा श्वान्तेक इत्यनया सरलतया अधगता विजयश्रीः। अभिवादय, अहमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य राजस्थानस्य अजमेर जनपदस्य यात्रां करिष्यति। प्रशासनस्य नववर्षपूर्त्यवसरे प्रधानमंत्री नरेंद्र मोदी अद्य अजमेर जनपदे एकां जनयात्रां सम्बोध्य भारतीय जनता पार्टी इत्यस्य दलस्य एकमासीयस्य जनसम्पर्काभियानस्य आरम्भं करिष्यति। अजमेर जनपदस्य कायड स्थली इत्यत्र आयोक्ष्यमाणायां महासभायां प्रधानमंत्री नरेंद्र मोदी स्वीय केन्द्र प्रशासनस्य नववर्षाणाम् उपलब्धिः जनतायाः समक्षं वदिष्यति। अपि च विकासस्य कार्ययोजनाम् अपि प्रदर्शयिष्यति। तत्रैव जनयात्रायाः पूर्वं प्रधानमंत्री नरेंद्र मोदी अजमेर जनपदस्य समीपे पुष्करक्षेत्रे ब्रह्ममन्दिरे अर्चनां करिष्यति। इतः परं प्रधानमंत्री नरेंद्र मोदी कयाद विश्रामस्थले एकां जनसभां सम्बोधयिष्यति। सभास्थले प्रायः 2 लाख जनेभ्यः जलरोधी विशिष्टं मण्डपं निर्मितमस्ति। प्रधानमन्त्रिणः यात्राम् अधिकृत्य अजमेर पुष्करयोः च सुरक्षायाः विशिष्टा व्यवस्था कृता अस्ति। गृहमन्त्री अमित शाह एतेषु दिनेषु मणिपुरस्य यात्रायाम् अस्ति। तत्र सः सुरक्षा विषये वरिष्ठैः अधिकारिभिः सह उपवेशनम् अकरोत्। अशान्तेः कारणम् अपाकर्तुम् अपि निर्दिष्टवान्। इम्फाले अद्य सुरक्षा समीक्षोपवेशनम् अपि करिष्यति। सहैव अद्य मणिपुरस्य मोरेह अथ कांगपोकपी इत्यनयोः क्षेत्रयोः निरीक्षणं करिष्यति। अमित शाह मोरेह स्थाने
विभिन्नानां स्थानीयसमूहानां प्रतिनिधिमण्डलेन सह वार्तां करिष्यति। अनन्तरं च काङ्गपोकपि इत्यत्र नागरिकसमाजसङ्घटनेन सह चर्चां करिष्यति। सः मणिपुरे साम्प्रदायिकहिंसया पीडितजनेभ्यः 10 लक्षरूप्यकाणां साहाय्यं प्रदातुम् उद्घोषणां कृतवान्। अपि च तेभ्यः परिवारेभ्यः प्रतिगृहं कश्चन एकः शासनवृत्तिं प्राप्नुयात्। गृहमन्त्रिणः अध्यक्षतायां राजनीतिकदलानाम् उपवेशनम् अभवत्, यस्मिन् शान्तिं विधातुं सहमतिः सर्वैः प्रकटिता। ध्यातव्यमस्ति यत् हिंसया सर्वाधिक प्रभावितस्य चुराचान्दपुरस्य अपि निरीक्षणम् एषः कृतवान्। नेपालस्य प्रधानमन्त्री पुष्पकमल दहल प्रचण्ड चतुर्दिवसीयायाम् आधिकारिकयात्रायाम् अद्य नवदिल्लीं प्राप्स्यति। गतवर्षे दिसम्बर मासे कार्यभारग्रहणानन्तरम् एषा तदीया प्रथमा द्विपक्षीया विदेशयात्रा भविष्यति। सः एकेन उच्चस्तरीयेन प्रतिनिधिमण्डलेन सह भारतयात्रां करिष्यति। अत्रावधौ देशयोः मिथः पुरातन सम्बन्धान् दृढान् कर्तुं प्रधानमन्त्रिणः नरेन्द्रमोदिना सह द्विपक्षीयां वार्तां करिष्यति। पुष्पकमल दहल प्रचण्डः एतस्मिन् अवसरे राष्ट्रपतिम् उपराष्ट्रपतिं च मेलिष्यति। एतदतिरिच्य नेपाल प्रधानमन्त्री उज्जैन स्थिते प्रसिद्धे महाकालेश्वर मन्दिरे अपि दर्शनार्थं गमिष्यति। कम्बोडिया देशस्य राष्ट्रपतेः नोरोदोम सिहामोनी इत्यस्य भारतयात्रायाः अद्य अन्तिमं दिनमस्ति। प्रायः षण्णां दशकानाम् अनन्तरं कम्बोडिया देशस्य राष्ट्रपतेः भारतयात्रा एषा प्रवर्तते। गतदिने सः राष्ट्रपतिवर्यां द्रौपदी मुर्मू इत्येतां प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अपि अमिलत्, यत्र सः देशस्य शीर्षनेतृत्वेन सह द्विपक्षीयां वार्तां कृतवान्। द्वयोः देशयोः सम्बन्धकारणात् एषा यात्रा महत्वपूर्णा मन्यते। भारत कम्बोडिया देशयोः मिथः सम्बन्धाः मैत्रीपूर्णाः सन्ति। देशयोः सभ्यतागताः, सांस्कृतिकाः, आर्थिकाः च सम्बन्धाः उत्तमाः सन्ति। ध्यातव्यमस्ति भारतं कम्बोडिया देशस्य विकासाय महत्वपूर्ण भूमिकां निर्वहति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे केन्द्रीय प्रशासनस्य देशस्य प्रगतौ उल्लेखनीय योगदानमस्ति। विदेशमन्त्री एस जयशंकरः डीडी न्यूज़ वाहिनीभिः साकं विशिष्टवार्तायाम् अकथयत् यत् भारतस्य प्रगतेः देशस्य कूटनीतिः वर्धते। पिछले 9 सालों में विदेश नीति में, कूटनीति में बहुत बड़ा परिवर्तन आया और इसके कई कारण हैं। सबसे बड़ा कारण है कि देश में बड़ा परिवर्तन आया। तो देश की जो जब क्षमता बढ़ती है, जब आप देखते हैं कि डिजिटल हो या हेल्थ हो या इकोनॉमी भी हो, तो दुनिया देखती है कि भारत किस गति से भारत की प्रगति हो रही है, भारत चुनौतियों का कैसे सामना कर रहा है। तो जैसे अब वो महामारी का समय था तो उन्होंने देखा कि अरे इन लोगों ने वैक्सीन भी उत्पादन किए हैं, वैक्सीनेशन भी कराया है, दुनिया को भी दिया है। उसके बाद बाकी बहुत सारे देश थे जिनकी इकोनॉमी जो है वो लुढ़क गई थी। हमारे यहाँ 6-7% ग्रोथ हो रहा है। फिर वो देखते हैं हमारी इंफ्रास्ट्रक्चर बढ़ रही है, बड़े बड़े कंपनी आ रहे हैं, FDI आ रही है। तो मैं कहूँगा सबसे बड़ा हमारे लिए कूटनीति में जो हमें जो बल मिलता है वो देश की प्रगति से मिलता है। विदेशमन्त्री एस जयशंकरः उक्तवान् यत् गतेषु 9 वर्षेषु भारतस्य विदेशनीतिं जनोन्मुखां कर्तुं गभीरप्रयत्नाः कृताः सन्ति। फलतः नूतनविदेशनीतेः लाभः जनसामान्येन अवाप्यते। प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रशासनस्य 9 वर्षाणि सम्पूर्णानि।
अस्मिन् अवसरे प्रधानमन्त्री नरेन्द्र मोदी देशस्य जनतां प्रति आभारं प्रकटितवान्। उक्तवान् च यत् प्रत्येकं निर्णयः जनतायाः पक्षे एव भवन्ति। नववर्षपूर्त्यवसरे गृहमन्त्रिणम् अमितशाहं, रक्षामन्त्रिणं राजनाथसिंहं समेत्य नैके केन्द्रीयमन्त्रिणः प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वस्य प्रशंसनम् अकुर्वन्। भाजपादलमपि अस्य कारणमस्ति। एतस्मिन् अवसरे प्रशासनस्य नववर्षाणाम् उपलब्धिः जनान् ज्ञापयितुं कटिबद्धं दृश्यते केन्द्र प्रशासनम्। महाराष्ट्रस्य मुख्यमन्त्री एकनाथ शिन्दे, उपमुख्यमन्त्री देवेन्द्र फडणवीसः च मुम्बई नगरस्य तटीयमार्ग परियोजनान्तर्गते प्रियदर्शिनी उद्याने द्वितीय भूमिगत मार्गस्य आरम्भाय भूमिपूजनं कृतवन्तौ। अनया परियोजनया मुम्बईवासिनां गमनागमनं सरलं भविष्यति। एते भूमिगत मार्गाः पश्चिम दक्षिण दिशोः मुम्बई नगरस्य समुद्रतटयात्रायाः समयं न्यूनं कृत्वा गमनागमनस्य सुविधां प्रदास्यन्ति। मुम्बई नगरस्य तटीय मार्ग परियोजना मुम्बई प्रशासनद्वारा यातायात प्रदूषण संबंधी समस्यानां निवारणाय आरब्धा आसीत्। मेरठ स्थिते गुरुकुल प्रभाताश्रमे गंगा दशमी पर्व अत्युत्साहेन आमानितम्। एतस्मिन् अवसरे वेद मंत्रोच्चर पुरस्सरं वैदिक यज्ञः समनुष्ठितः। समारोहं संबोधयता गुरुकुलस्य कुलाधिपतिना स्वामी विवेकानंद सरस्वती वर्येण उक्तं यत् भारतस्य संस्कृतिः विश्वस्य प्राचीनतमा संस्कृतिः अस्ति। यदा वयं संकल्पं पठामः तदा अस्माकं गौरवशालिन्याः परम्परायाः एव स्मरणं कुर्मः। अस्माकीनासु अत्यन्तं सूक्ष्मासु अपि परम्परासु महान्तं सन्देशाः निहिताः भवन्ति। तत्रैव गुरुकुल कांगड़ी विश्वविद्यालयस्य कुलपतिना प्रोफेसर सोमदेव शतांशु वर्येण गुरुकुल शिक्षा पद्धतिः समाजाय आदर्शरूपा प्रतिपादिता। अवधातव्यं यत् गंगा तीर स्थिते गुरुकुल प्रभाताश्रमे गंगा दशमी पर्व आलक्ष्य नैके श्रद्धालवः गुरुकुलस्य पूर्वछात्राः च प्रतिवर्षम् अत्र सम्मिलिताः भवन्ति। उत्तर कोरिया देशेन बुधवासरे उक्तं यत् तेषां प्रथमस्य गुप्तचरोपग्रहस्य परीक्षणम् असफलतां गतम्। उत्तर कोरिया देशेन संसूचितं यत् गुप्तचरोपग्रहं नयत् प्रक्षेपास्त्रं स्वीये प्रथमे द्वितीये च चरणे कोरिया सम्बद्धस्य प्रायद्वीपस्य पश्चिमतटवर्तिनि जले दुर्घटनाग्रस्तः अभवत्। ते विफलतायाः कारणानि ज्ञातुं यतमानाः सन्ति। खेलो इंडिया यूनिवर्सिटी गेम्स इत्येतासु क्रीडासु अद्य दिल्ल्याः कर्णी सिंह शूटिंग रेंज इत्यत्र आयोजितायाः लक्ष्यवेध क्रीडायाः अद्य अन्तिमं दिनमस्ति। नैकेभ्यः पदकेभ्यः एषा स्पर्धा प्रवर्तते। तत्रैव बैडमिंटन, वेटलिफ्टिंग, मुष्टि स्पर्धाः अपि आयोक्ष्यन्ते। ग्रेटर नोएडा इत्यत्र भारोत्तोलन स्पर्धा, मुष्टि स्पर्धा च आयोजयिष्येते। एतासु क्रीडासु शीर्षस्थाने जैन यूनिवर्सिटी इत्येषः विश्वविद्यालयः दृश्यमानः अस्ति। फ्रेंच ओपन टेनिस प्रतियोगितायाः पुरुषैकल वर्गे महापरिवर्तनम् अभवत्। द्वितीय वरीयता प्राप्तः डेनिल मेदवेदेवः परास्तः सन् क्रीडा बाह्यः अभवत्। चतुर्थ वरीयता प्राप्तः कैस्पर रूडः द्वितीय चक्रे प्रविष्टः। महिला एकल वर्गे शीर्षस्थितया ईगा श्वान्तेक इत्यनया सरलतया विजयश्रीः अधिगता। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।